ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ चतुर्विंशोऽध्यायः। श्रीभगवानुवाच अथ तेषां प्रवक्ष्यामि सांख्यं पूर्वैर्विनिश्चिता यद्विज्ञाय पुमान् सद्यो जह्याद् वैकल्पिकं भ्रम आसीज्ज्ञानमथो ह्यर्धा एकमेवा विकल्पिता यदा विवेकनिपुणा आदौ कृतयुगे युगे तन्माया फलरूपेण केवलं निर्विकल्पिता वाङ्मनोगोचरं सत्यं द्विधा समभवद्बृहत् तयोरेकतरो ह्यर्था प्रकृतिः शोभयात्मिका ज्ञानं त्वन्यतमो भावः पुरुषः सोऽभिधीयते तमो रजः सत्त्वमिति प्रकृतेर्भवन गुणाः मया प्रक्षोभ्यमाणाय पुरुषानुमतेन च तेभ्यः समभवत् सूत्रं महान् सूत्रेण संयुतः ततो विकुर्वतो जातो अहङ्कारो यो विमोहनः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् तन्मात्रेन्द्रियमनसां कारणं चिन्मयः अर्थस्तनमात्रिका जज्ञे तामसादिन्द्रियाणि च तैजसा देवता आसन्नेकादश च वैकृतात् मया संचोदिता भावा सर्वे संहत्यकारिणः अण्डमुत्पादयामासुरममायतनमुत्तमम् तस्मिन्नहं समभवा मण्डे सलिलसंस्थितौ मम नाभ्यामभूत पद्मं विषवाख्यं तत्र चात्मभूः सोऽसृजत्तपसा युक्तो रजसा मदनुग्रहात् लोकान् सपालान् विश्वात्मा भूर्भुवः स्वरिति त्रिधा लो देवानामूक आसीश्वर भूतानां च भुवः पदम्
मर्त्यादीनां च भूर्लोकः सिद्धानां तृतीयात् परम् अधोसुराणां नागानां भूमिर्लोको सृजत् प्रभुः त्रिलोक्याङ्गतयः सर्वाः कर्मणां त्रिगुणात्मनाम् योगस्य तपसश्चैव न्यासस्यागतयो मलाः महर्जनस्तपः सत्यं भक्तियोगस्य मदगतिः मया कालात्मना धात्रा कर्मयुक्तमिदं जगत् गुणप्रवाह एतस्मिन्नुन्मज्जति निमज्जति अणुर्वृहत् कृशस्थूलो यो यो भावः प्रसिद्ध्यति सर्वोऽप्युभयसंयुक्तः प्रकृत्या पुरुषेण च यस्तु यस्यादिरन्तश्च स वै मध्यं च तस्य स विकारो व्यवहारार्थो यथा तैजस पार्थिवा यदुपादाय पूर्वस्तु भावो विकुरुते परम् आदिरन्तो यदा यस्य तत्सत्यामभिधीयते प्रकृतिर्यस्योपादानामाधारः पुरुषः परः सतोऽभिव्यञ्जकः कालो ब्रह्म तत्त्रितयं त्वः सर्गा प्रवर्तते तावद् पौरवापर्येण नित्यशः महान् गुणविसर्गार्थः स्थित्यन्तो यावदीक्षणा विराण्मया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाया विशेषाय कल्पते भुवनैः सह अन्ये प्रलीयते मर्त्यामन्नं धाना सुलीयते धाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सु प्रलीयते गन्ध आपश्च स्वगुणे रसे लीयते ज्योतिषिरसो ज्योतिरूपे प्रलीयते रूपं वायौ च स च स्पर्शे लीयते सोऽपि चाम्बरे अम्बरं शब्दतन्मात्रा इन्द्रियाणि स्वयोनिषु योनिरवैकारिके सौम्या लीयते मनसीश्वरे
शब्दभूतादिमप्येति भूतादिर्महति प्रभुः सलीयते महान् स्वीषु गुणेषु गुणवत्तमः ते व्यक्ति संप्रलीयन्ते तत्काले लीयते व्यये कालो मायामये जीवे जीव आत्मनि मय्यजे आत्मा केवल आत्मस्थ विकल्पापाय लक्षणः एवमनवीक्षमाणस्य काल कथं वैकल्पिको भ्रमः मनसो हृदि तिष्ठेता व्योम्निवारकोदये तमः एष सांख्य विधि प्रोक्ता संशय ग्रंथि भेदनः प्रतिलोमानुलोमाभ्यां परावरदृशामया स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् एकादश स्कन्धे चतुर्विंशोऽध्यायः। स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्याम संहितायाम् एकादशोऽध्यायः। अथ पञ्चविंशोऽध्यायः। श्रीभगवानुवाच गुणानामसमिश्राणां पुमान् येन यथा भवेत् तन्मे पुरुषवर्येदामुपधारय संसतः समोदमस्ति दीक्षेक्षा तपः सत्यं दया स्मृतिः तुष्टिस्त्यागो स्पृहा श्रद्धा ह्रीर्दयादि स्वनिर्वृतिः काम ईहा मदस्तृष्णास्तम्भ आशीर्भिदा सुखा मदोत्साहो यशः प्रीतिर्हास्यं वीर्यं बलोद्यमः क्रोधो लोभो नृतमहिंसा यान्त्यादम्भाक्लमः कलिः शोको मोह विषादार्ति निद्रासाभिरनुद्यमः सत्त्वस्य रजसश्चैतास्तमसश्चानुपूर्वशः वृत्तयो वर्णितप्राया सन्निपातमथो शृणु सन्निपातस्त्वहमिति ममेत्युद्धवयामतिः व्यवहारः सन्निपातो मनोमातेन्द्रियासुभिः धर्मे चार्थे च कामे च यदासौ परिनिष्ठितः गुणानां सन्निकर्षोऽयं श्रद्धारतिधनावहः प्रवृत्तिलक्षणे निष्ठा पुमान् यर्हि ग्रहाश्रमे स्वधर्मे चा
अनुतिष्ठेता गुणानां समितिर्हि सा पुरुषं सत्त्वसंयुक्ता मनोमीया क्षमादिभिः कामादिभिरजो युक्तं क्रोधाद्यैस्तमसा युता यदा भवति मां भक्त्या निरपेक्षा स्वकर्मभिः तं सत्त्वप्रकृतिं विद्या पुरुषं स्त्रियमेव वा यदा आशिष आशास्या मां भजेता स्वकर्मभिः तं रजा प्रकृतिं विद्याधिसामाशास्य तामसा तं रजा प्रकृतिं विद्याधिंसामाशास्य तामसा सत्त्वं रजस्तम इति गुणा जीवस्य नैव मे चित्तजायैस्तु भूतानां सज्जमानो निबध्यते यदेतरौ जये सत्वं भास्वरं विशदं शिवा तदा सुखेन युज्येता धर्मज्ञानादिभिः पुमान् यदा जयेतमः सत्त्वं रजः संगं भिदाचला तदा दुःखेन युज्येत कर्मणा यशसा श्रिया यदा जयेद्रजः सत्त्वं तमो मूढं लयं जडा युज्येत शोकमोहाभ्यां निद्रया हिंसयाशया यदा चित्तं प्रसीदेत इन्द्रियाणां च निर्वृतिः देहे भयं मनोसंगं तत्सत्त्वं विद्धि मत्पदा विकुर्वन् क्रियया चाधीरनिर्वृत्तिश्च चेतसाम् गात्रा स्वास्थ्यं मनोभ्रान्तं रज एतैर्निशामय सीदच्चित्तं विलीयेत चेतसो ग्रहणे क्षमा मनो नष्टं तमो ग्लानिस्तमस्तदुपधारय एधमाने गुणे सत्त्वे देवानां बलमेधते असुराणां च रजसि तमसि युद्धव रक्षसा सत्त्वाज्जागरणं विद्या रजसा स्वप्नमादिशेत् प्रस्वापं तमसा जन्तोस्तुरीयं त्रिषु सन्तता उपर्युपरि गच्छन्ति सत्त्वेन ब्राह्मणा जना तमसा धोध आमुख
मुख्या रजसान्तरचारिणः सत्त्वे प्रलीना स्वर्यान्ति नरलोकं रजोलया तमोलयास्तु निरयं यान्ति मामेव निर्गुणा मदर्पणं निष्फलं वा सात्विकं निजकर्म तत् राजसं फलसङ्कल्पमहिंसा प्रायारितामसा कैवल्यं सात्विकं ज्ञानं रजो वैकल्पिकं च यत् प्राकृतं तामसं ज्ञानं मन्निष्ठं निर्गुणं स्मृता वनं तु सात्विको वासो ग्रामो राजस उच्यते तामसं द्यूतसदनं मन्निकेतं तु निर्गुणा सात्विकः कारको संगी रागान्धो राजस स्मृतः तामसस्मृति विभ्रष्टो निर्गुणो मदपाश्रयः सात्विक्याध्यात्मिकी श्रद्धा कर्म श्रद्धा तु राजसी तामस्य धर्मे या श्रद्धामस्येवायां तु निर्गुणा तथ्यं पूतमनायस्तामाहार्यं सात्विकं स्मृता राजसं चेन्द्रियप्रेष्ठं तामसं चार्दिता शुचि सात्विकं सुखमात्मोत्थं विषयोत्थं तु राजसम् तामसं मोहदैन्योत्थं निर्गुणं मदपाश्रया द्रव्यं देशाफलं कालो ज्ञानं कर्म च कारकः श्रद्धावस्थाकृतिर्निष्ठा नैर्गुण्या सर्व एव हि सर्वे गुणमया भावा पुरुषा व्यक्तधिष्ठिता दृष्टं श्रुतमनुध्यातं बुद्ध्या वा पुरुषर्षभा एता संसृतयः पुंसो गुणकर्म निबन्धना येने मे निर्जिताः सौम्या गुणा जीवेन चित्तजा भक्ति योगेन मन्निष्ठ मद्भावाय प्रपद्यते तस्माद्देहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवम् गुणसङ्गं विनिर्धूय मां भजन्तु विचक्षणा निसङ्गो मां
भजेद विद्वान् अप्रमत्तो जितेन्द्रियः निसंगो मां भजेद विद्वान् अप्रमत्तो जितेन्द्रियः रजस्तमश्चाभिजये सत्त्वसंसेवया मुनिः रजस्तमश्चाभिजये सत्त्वसंसेवया मुनिः सत्त्वं चाभिजयेद् युक्तो नैरपेक्षेण शान्तधीः सत्त्वं चाभिजयेद् युक्तो नैरपेक्षेण शान्तधीः सम्प्रपद्ये गुणैर्मुक्तो जीवो जीवं विहाय माम् सम्पद्यते गुणैर्मुक्तो जीवो जीवं विहाय माम् जीवो जीवविनिर्मुक्तो गुणैश्चाशय सम्भवै जीवो जीवविनिर्मुक्तो गुणैश्चाशय सम्भवै मयैव ब्रह्मणा पूर्णो न बहिर्नान्तरश्चरेत् मयैव ब्रह्मणा पूर्णो न बहिर्नान्तरश्चरेत् स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे पञ्चविंशोऽध्यायः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे पञ्चविंशोऽध्यायः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की जय हो।